नमः सर्वेभ्यः। भविष्यत् भारतस्य इति यः अस्ति इतिहासे इत्यस्यां व्याख्यामालायां भवतां समेषां स्वागतम्। श्रीमद् वाल्मीकीयरामायणस्य सुन्दरकाण्डात् जीवनोपयोगिनः विषयान् ज्ञातुं प्रयत्नं कुर्वन्तः भवामः। तस्मिन्नेव मार्गे अग्रे सरामः। हनुमान् रावणस्य अन्तःपुरे प्रविश्य तत्र सुप्तासु स्त्रीषु सीतायाः अन्वेषणं चकार। परं क्वापि तां सीतां न ददर्श। अन्वेषणवेलायां हनुमतः मनसि काचित् चिन्ता समभूत्। तद्यथा परदारावरोधस्य प्रसुप्तस्य निरीक्षणम् इदं खलु ममात्यर्थं धर्मलोपं करिष्यति इति। तदर्थः किमियं मदीया परदारावलोकनरूपा चेष्टा मम धर्मस्य लोपं करिष्यति इति। तत्र स्मृतिग्रन्थेषु परदारावलोकनं महत्पापत्वेन गणितं वर्तते। यथा कूर्मपुराणे वचनमिदं श्रूयते, न नग्नां स्त्रियम् ईक्षेत पुरुषं वा कदाचन इति। सामान्येनैव नग्नां स्त्रीं नग्नं पुरुषं वा न पश्येत जीवः इति निर्दिष्टं वर्तते। तथैव मनुना अपि उपेत्य स्नातको विद्वान् नेक्षेन्नग्नां परस्त्रियं सरहस्यं च संवादं परस्त्रीषु विवर्जयेत् इति। परस्त्रीषु संवादादिकं वर्जयेत् इत्युक्तं वर्तते। प्रकृते च हनुमान् रावणस्य अन्तःपुरे इतस्ततः सुप्ताः परस्त्रियः ददर्श। एवं परदारावलोकनेन मया धर्मस्य व्यतिरेकः कृतो वा इति बहुधा अचिन्तयत्। परं समनन्तरमेव तथा न कृतम् इति निश्चितो अभवत्। तत्र हनुमान् स्वयं समाधत्ते, इयं या परदारावलोकनरूपा चेष्टा मया कृता तत्र न किञ्चित् अन्यल्लक्ष्यं वर्तते। सीतान्वेषणाख्यमेव लक्ष्यं निमित्तीकृत्य मया परदाराः दृष्टाः। अपि च मे मनसि न किञ्चित् वैकृत्यं नाम विकारः वर्तते। तस्मात् न कश्चित् धर्मस्य व्यतिरेकः मया कृतः इति निश्चितबुद्धिरभवत्। अस्मिन् प्रसङ्गे हनुमतः वचनत्वेन महान् विषयः कश्चन बोधितः वर्तते। हनुमतः वचनानि इमानि, मनो हि हेतुः सर्वेषाम् इन्द्रियाणां प्रवर्तने शुभाशुभस्वस्थासु तच्च मे सुव्यवस्थितम् इति। अस्य अयमर्थः इन्द्रियाणां पुण्यकर्मसु वा पापकर्मसु प्रवर्तने मन एव हेतुः भवति। एकं कार्यं कर्तुं प्रवृत्ते सति तस्मिन् कार्ये सदसद्विचारः कर्तव्यः। तदनन्तरमेव तस्मिन् कार्ये प्रवृत्तिः कर्तव्या। तद्विहाय रागद्वेषं निमित्तीकृत्य कार्ये क्रियमाणा प्रवृत्तिः पापाय भवति इति बोधयति। किञ्च हनुमान् वदति, इत्थं कार्यप्रवृत्तौ महत् हेतुत्वेन विद्यमानं मनः मे सुष्ठु व्यवस्थितं वर्तते। तदर्थः मया मम मनः नियन्त्रितमस्ति। अतः परदारेषु रागेण सह मया दृष्टिः न विहिता। तस्मात् कारणात् मदीया इयं परदारावलोकनरूपा प्रवृत्तिः न पापाय इति निश्चिनोति। अत्र इदमवधेयं यत् पुण्यपापावस्थायां स्वस्य चित्तमेव साक्षी भवति। तस्मात् मनसः नियन्त्रणे सदसद्भेदं ज्ञातुं प्रभवामः। अत एव खलु श्रूयते, मनो धावति सर्वत्र मदोन्मत्तगजेन्द्रवत् ज्ञानाङ्कुशसमाबुद्धिः
तस्य नो चलते मनः इति। अस्य अयमर्थः यथा मदेन उन्मत्तः गजः न किमपि पश्येत् स्वमार्गे विद्यमानम् आगच्छन्तं वा सर्वमपि दूरे क्षिपेत् नियन्त्रणं विना सर्वत्र विहरेत् तथा अस्माकं मनोऽपि यदि मदेन उन्मत्तावस्थामाप्नुयात् तर्हि नियन्त्रणं विना सर्वत्र नाम सत्कर्मसु असत्कर्मसु च अविचार्य प्रवृत्तिं कुर्यात्। परं यदा स एव गजेन्द्रः अंकुशेन नियन्त्रितः भवेत् तदा सुष्ठु एव आचरेत्। तद्वदेव अंकुशसमाना अस्माकं बुद्धिः यदा ज्ञानेन परिपूरिता भवेत् तदा अस्माकं मनः नियन्त्रितं सत् सत्कर्मसु एव प्रवृत्तिं कुर्यात् नान्यत्र। इत्थं यन्मनः मदेन उन्मत्तावस्थां प्राप्नोति तन्मनः मत्तगजस्येव गतिमाप्नोति। तर्हि किं कर्तव्यम् इति पृष्टे मनसः नियन्त्रणे ध्यानं विधेयं। तत्किं सामान्यं वा इति पृष्टे तत्र समाधानम् इदमेव। अभ्यासेन असाध्यमपि साधयितुं शक्नुमः इति। कार्यप्रवृत्तेः पूर्वम् एकवारं तस्य कार्यस्य विषये न मनसा परं बुद्ध्या सदसद्विचारः कर्तव्यः। तदनन्तरमेव तस्मिन् कार्ये प्रवृत्तिः उचिता उत न इति ज्ञातुं प्रभवामः। तस्मात् मनो मास्तु ते क्लेशधः क्रोधलेशो मनो मास्तु कामो विकारस्य मूलं मनो मामदं दुष्टमङ्गीकुरुत्वं मनो मास्तु ते मत्सरो मा च दम्भः। इत्युक्तरीत्या मनसि क्लेशदायकस्य क्रोधस्य लेशांशोऽपि न भवेत् तथा सर्वस्यापि विकारस्य मूलं यः कामः सोऽपि न भवेत्। एवं मनसि दुश्चिन्ता वा मदता न स्यात्। तथैव मनसि मात्सर्यं दम्भो वा कदापि न भवेत्। इत्थम् एतेषां परित्यागेन अस्माकं मनः सुनियन्त्रितं सत् सर्वदा सद्विषयेषु एव प्रवृत्तिं कुर्यात्। इत्थम् अनुमच्चिन्तनद्वारा मनसः नियन्त्रणविषये महान्तं विषयम् अस्मभ्यं बोधयति आदिकविः। धन्यवादाः। पुनः मिलामः।